श्रीगणेशाय नमः। मूलरामायण। ॐ तपः स्वाध्याय निरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रत चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। एतच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षि त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं। श्रोत्वा च त्रिलोकज्ञो वाल्मीके नारदो वचः श्रूयतामिति चामन्त्र्य प्रहिष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणा मुने वक्ष्याम्यहं बुद्ध्वा तैर्योक्तः श्रूयतां नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांशो महाबाहु कम्बुग्रीवो महाहनो महोरस्को महेश्वासो गूढजत्रुररिन्दम अजानुबाहुः सुशिरा शूललाट सुविक्रमः शमः संविभक्तांग स्निग्धवर्ण प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवाञ्चुवलक्षणः धर्मज्ञः सत्यसङ्गश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्न शुचिरवश्य समाधिमान् प्रजापतिसमः श्रीमान् धाता रिपुनिषूदन रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदांगतत्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुर्दीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेते कौशल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुनां सदृशो वीर्ये सोमवत प्रियदर्शन कालाग्निसदृशः क्रोधे क्षमया पृथ्वी समः धनदेन समस्त्यागे सत्ये धर्म इवापर त्वमेव गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं ज्येष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया तस्याभिषेकसंभारान् दृष्ट्वा भार्यात् कैकेयी पूर्वदत्तवरां देवी वरमेन मयाचत विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामाश्रुतं रामं दशरथप्रियं स जगाम वनं वीर प्रतिज्ञामनुपालयन् पितुर्वचन्निर्देशात् कैकेय्याप्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणो नु जगामः स्नेहाद्विनयसम्पन्ना
सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातु सौभ्रात्रमनुदर्शयन् जनकस्य कुले जाता देवमायेव निर्मिता रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमां वधू सीताप्यनुगता रामं शशीनं रोहिणी यथा पारैनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकुले व्यसर्जयत गुह्यमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नन्दिस्तीर्वा बहूदका चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणा वनेत्रः देवगन्धर्वसङ्काशस्तत्र ते नमयन् सन्मुखं चित्रकूटं गते रामे पुत्रशोकस्तुरस्तदा राजा दशरथः स्वर्गजगाम विलपन् सुतं गते तु तस्मिन् भरत वसिष्ठप्रमुखैर्द्विज नियोज्यमानो राज्याय नैच्छद्राज्यं महाबल स जगाम वनं वीरो रामपादाप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद भ्रातरं राम मार्यभावपुरस्कृतः तमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत रामोऽपि परमोदार सुमुख सुमहायस न चैच्छत्पितुरादेशाद् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास्ततो भरतं भरताग्रजः स काममनवाप्स्यैव रामपादावुपस्पृशन् नन्दिग्रामेत्करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसङ्घो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकानप्रविवेशः प्रविश्य तु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहेन्द्रं शरासनं खड्गं च परं प्रीतस्तूष्णीचाक्षयशायकौ वसस्तस्य रामस्य वने वनचरैः ऋषयोऽभ्यागमन् सर्वे वधाया सुरराक्षसां स तेषां प्रतिशुश्राव राक्षसानान्तदा वने प्रतिज्ञाश्च रामेण वधः सञ्जति राक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्याद् द्युद्युत्कान् सर्वराक्षसान् खरं त्रिशरं चैव दूषणं चैव राक्षसम् निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां राक्षसां निहतान्यासन् सहस्राणि चतुर्दशः ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं
वार्यमाणः सुबहुशो मारीचेन शरावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचस्तस्यास्त्रमपदं तदा तेन मायाविना दूरं पवाह्य नृपतात्मजौ जहार भार्या रामस्य गृद्धं हत्वा जटायुषं गृधं च निहतं दृष्ट्वा हृत्वा श्रुत्वां च मैथिलीं राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृद्धं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नामरूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चास्य कथयामास सबरीं धर्मचारिणीं श्रवणां धर्मनिपुण्यामधिगच्छेति राघवः सोऽव्यगच्छन्महातेजा सबरी शत्रुशोधनः सवर्या पूजितः सम्यग्रामो दशरथात्मजः पम्पातीरे हनुमता संगतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं संसद्रामं महाबल अधीतस्यावृत्तं सीतायश्च विशेषतः सुग्रीवश्चापि तत्सर्व श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतिश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथन् प्रति रामायावेदितं शर्व प्रणयाददुःखितेन च प्रतिज्ञातं च रामेण तदा बालिवधं प्रति बालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासी नित्यं वीर्येण राघवे राघव प्रत्ययार्थ तु दुन्दुभे कायमुत्तमं ददर्शयामास सुग्रीवो महापर्वतसन्निधम् उतस्मयित्वा महाबाहु प्रेक्ष्य चास्ति महाबल पादाङ्गुष्ठेन चिक्षेप सम्पूर्णदशयोजनं बिभेद च पुनस्तालान् सप्तैकेन महेशुणा गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतं नास्तेन विश्वस्तः स महाकपि किष्किन्धां रामसहितो जगां च गुहां तदा ततो गर्जध्वरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदां तारा सुग्रीवेण समागतः निजदान च तत्रैनं शरेणेकैन राघवः ततः सुग्रीववचनाद् गत्वा बालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत स च सर्वान् समानीय वानरान् वानरसभः दिशा प्रस्थापयामास दिक्षुर्जनकात्मजां ततो गृद्धस्य वचनात् सम्पातेर्हनुमान् बलि शतयोजनविस्तीर्ण पुप्लवे लवणार्णवम् तत्र लङ्का समासाद्य पुरीं रावणपालितं ददर्श सीतां ध्यायन्ती मशोकवनिकां गतां निवेदयित्वाभिज्ञानं प्रभृतिं निवेद्य च समास्य वास्य च वैदेही मर्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि
शूरमोक्षं च निष्प्रक्ष्य ग्रहणं समुपागमत अस्त्रेणोन्मुक्तात्मानं ज्ञात्वा पैतामहद्वरात् मर्षयन् राक्षसान् वीरो यन्त्रिणस्तदा यदृच्छया ततो दग्ध्वां पुरी लङ्का मृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान्महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयमेयात्मा दृष्टा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदधे समुद्रं क्षोभयामास सैरादित्यन्सन्निभये दर्शयामास चात्मानं समुद्रः सरितां पतिं समुद्रवचनाच्चैव नलं सेतुमकारयत तेन गत्वां पुरी लङ्का हत्वा रावणमाहवे रामः सीतामनो प्राप्य परां व्रीडामुपागमत तमुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सीता विवेशज्वलनं शतिः ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां कर्मणां तेन महता त्रैलोक्यं सचराचरं सदैवर्षिणं तुष्टं राघवस्य महात्मनः बभौ रामः समपृष्टः पूजितं सर्वदैवतः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाय च वानरान् अयोध्यां प्रस्थितो राम पुष्पकेण सुहृद्वृतः भारद्वाजस्त्रं गत्वा रामः सत्यपराक्रमं भरतस्यान्तिके रामो हनुमन्तं व्यसर्जयत पुनराख्यायिकां जलपन् सुग्रीवसहितस्तदा पुष्पकं तस्मारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटाहित्वा भातृभिः सहितो नघः रामः सीतां नु प्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टमुदितो लोकस्तुष्टो पुष्टसुधार्मिकः निरामयो यरोगश्च दुर्भिक्ष भयवर्जितः न पुत्रमरणं केचित् द्रक्ष्यन्ति पुरुषः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रता न चाग्निजयं भयं किञ्चनाप्युमञ्जति जन्तवः न वातजं भयं किञ्चिन्नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्यानुतानि च नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेघशतैर्दृष्ट्वा तथा बहुसुवर्णकै गवां कोटस्ययुक्तं दृष्ट्वा विद्वयो विधिपूर्वकम् असंख्येन धनं दत्त्वा ब्राह्मणेभ्यो महायशः राजवंशान् शतगुणान् अस्थानपयिष्यति राघवः चातुर्वर्ण्य च लोकेऽस्मिन् स्वे स्वे धर्मे नियोज्यति 10 वर्षसहस्राणि 10 वर्षशतानि च रामो राज्यमुपाश्रित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संमितं यः पठेद् रामचरितं
सर्वपापौ प्रमुच्यते। एतदाख्यान्नमायुष्यं पठन् रामायणं नरः स पुत्रपौत्रः सगण प्रेत्यै स्वर्गे महीयते। पठन् द्विजो वा क्षिशभत्वमीया तस्या क्षत्रियो भूमिपतित्वमीयात्। वणिक्जनः पुण्यफलत्वमीया जनश्च शूद्रोऽपि महत्त्वमीयात्। इत्यार्षे श्रीमद्रामायणे वाल्मीके आदिकाव्ये प्रथम सर्गः रामचन्द्रशरणं समर्पयामि।